नमो भगवते वासुदेवाय। राजोवाच निशम्य देवः स्वभटोपवर्णितं प्रत्याह किन्तान् प्रति धर्मराजः। एवं हताज्ञो विहतान् मुरारेर्नैदेशिकैर्यस्य वशे जनोऽयम्। यमस्य देवस्य न दण्डभङ्गः कुतश्च न ऋषे श्रुतपूर्व आसीत्। एतन्मुने वृश्चति लोकसंशयन्न हि त्वदन्य इति मे विनिश्चितम्। श्रीशुक उवाच भगवत्पुरुषैराजन्याम्याः प्रतिहतोद्यमाः पतिं विज्ञापयामासुर्यमं संयमनीपतिम्। यमदूता ऊचुः कति सन्तीह शास्तारो जीवलोकस्य वै प्रभो। त्रैविध्यं कुर्वतः कर्मफलाभिव्यक्तिहेतवः। यदि स्युर्बहवो लोके शास्तारो दण्डधारिणः। कस्य स्यातान्न वा कस्य मृत्युश्चामृतमेव वा। किन्तु शास्त्रबहुत्वे स्याद्बहूनामिह कर्मिणां। शास्त्रत्वमुपचारो हि यथा मण्डलवर्तिनाम्। अतस्त्वमेको भूतानां सेश्वराणामधीश्वरः। शास्तादण्डधरो नृणां शुभाशुभविवेचनः। तस्य ते निहतो दण्डो न लोके वर्ततेऽधुना। चतुर्भिरद्भुतैः सिद्धैराज्ञाते विप्रलम्भिता। नीयमानन्तवादेशादस्माभिर्यातनागृहान्। व्यमोचयन् पातकिनं छित्त्वा पाशान् प्रसह्यते। तांस्ते वेदितुमिच्छामो यदि नो मन्यसे क्षमम्। नारायणेत्यभिहिते मा भैरित्याययुर्द्रुतम्। श्रीशुक उवाच इति देवः स आपृष्टः प्रजासंयमनो यमः। प्रीतः स्वदूतान् प्रत्याह स्मरन् पादाम्बुजं हरेः। यम उवाच परो मदन्यो जगतस्तस्थुषश्च ओतं प्रोतं पटवद्यत्र विश्वम्। यदंशतोऽस्य स्थितिजन्मनाशानस्योतवद्यस्य वशे च लोकः। यो नामभिर्वाचि जनान्निजायां बध्नाति तन्त्यामिव दामभिर्गाः। यस्मै बलिन्त इमे नाम कर्मनिबन्धबद्धाश्चकिता वहन्ति। अहं महेन्द्रो निरृतिः प्रचेताः सोमोऽग्निरीशः पवनोऽर्को विरिञ्चः। आदित्यविश्वे वसवोऽथ साध्यामरुद्गणा रुद्रगणाः ससिद्धाः। अन्ये च ये विश्वसृजो मरेशा भृग्वादयो स्पृष्टरजस्तमस्काः। यस्येहि तन्न विदुस्पृष्टमायाः सत्त्वप्रधाना अपि किन्ततोऽन्ये। यं वै न गोभिर्मनसा सुभिर्वा हृदा गिरा वा सुभृतो विचक्षते। आत्मानमन्तर्हृदि सन्तमात्मनाञ्चक्षुर्यथैवाकृतयस्ततः परम्। तस्यात्मतन्त्रस्य हरेरधीशितुः परस्य मायाधिपतेर्महात्मनः। प्रायेण दूता इह वै मनोहराश्चरन्ति तद्रूपगुणस्वभावाः। भूतानि विष्णोः सुरपूजितानि दुर्दर्शलिङ्गानि महाद्भुतानि। रक्षन्ति तद्भक्तिमतः परेभ्यो मत्तश्च मर्त्यानथ सर्वतश्च। धर्मं तु साक्षाद्भगवत्प्रणीतं न वै विदुरऋषयो नापि देवाः। न सिद्धमुख्या असुरा मनुष्याः कुतश्च विद्याधरचारणादयः। स्वयंभूर्नारदः शम्भुः कुमारो कपिलो मनुः। प्रह्लादो जनको भीष्मो बलिर्वैयासकिर्वयम्।
द्वादशैते विजानीमो धर्मं भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं यज्ञात्वामृतमश्नुते एतावानेव लोकेऽस्मिन् पुंसां धर्मः परस्मृतः भक्तियोगो भगवति तन्नामग्रहणादिभिः नामोच्चारणमाहात्म्यं हरेः पश्यत पुत्रकाः अजामिलोऽपि येनैव मृत्युपाशादमुच्यत एतावतालमघनिर्हरणाय पुंसां सङ्कीर्तनं भगवतो गुणकर्मणाम्नां विकृष्य पुत्रमघवान् यदजामिलोऽपि नारायणेति म्रियमाण इयाय मुक्तिम् प्रायेण वेद तदिदन्न महाजनो यन्देव्या विमोहितमतिर्बत माययालं त्रय्याञ्जडीकृतमतिर्मधुपुष्पितायां वैतानिके महति कर्मणि युज्यमानः एवं विमृश्य सुधियो भगवत्यनन्ते सर्वात्मना विदधते खलु भावयोगम् ते मेन दण्डमर्हन्त्यथ यद्यमीषां स्यात्पातकं तदपि हन्त्युरुगायवादः ते देवसिद्धपरिगीतपवित्रगाथा ये साधवः समदृशो भगवत्प्रपन्नाः तान्नोपसीदत हरेर्गदयाभिगुप्तान्नैषां वयं न च वयः प्रभवामदण्डे तानानयध्वमसतो विमुखान् मुकुन्दपादारविन्दमकरन्दरसादजस्रं निष्किञ्चनैः परमहंसकुलैरसज्ञैर्जुष्टाद्गृहे निरयवर्त्मनि बद्धतृष्णान् जिह्वानवक्ति भगवद्गुणनामधेयञ्चेतश्च न स्मरति तच्चरणारविन्दम् कृष्णाय नो नमति यच्छिरये कदापि तानानयध्वमसतो कृतविष्णुकृत्यान् तत्क्षम्यतां स भगवान् पुरुषः पुराणो नारायणः स्वपुरुषैर्यदसत्कृतन्नः स्वानामहो न विदुषां रचिताञ्जलीनां क्षान्तिर्गरीयसि नमः पुरुषाय भूम्ने तस्मात् सङ्कीर्तनं विष्णोर्जगन्मङ्गलमंहसां महतामपि कौरव्यविद्यैकान्तिकनिष्कृतिं शृण्वतां गृणतां वीर्याण्युद्दामानि हरेर्मुहुः यथा सुजातया भक्त्या शुद्धेन्नात्मा व्रतादिभिः कृष्णाङ्घ्रिपद्ममधुलिन्न पुनर्विसृष्टमायागुणेषु रमते वृजिनावहेषु अन्यस्तु कामहत आत्मरजः प्रमार्ष्टुमीहेतकर्म यत एव रजः पुनः स्यात् इत्थं स्वभर्तृगदितं भगवन्महित्वं संस्मृत्य विस्मितधियो यमकिङ्करास्ते नैवाच्युताश्रयजनं प्रतिशङ्कमाना द्रष्टुञ्च बिभ्यति ततः प्रभृति स्मराजन् इतिहासमिमं गुह्यं भगवान् कुम्भसम्भवः कथयामास मलय आसीनो हरिमर्चयन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे यमपुरुषसंवादे तृतीयोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।